ॐ विनायकाय नमः। ॐ विघ्नराजाय नमः। ॐ गौरीपुत्राय नमः। ॐ गणेश्वराय नमः। ॐ स्कन्दाग्रजाय नमः। ॐ अव्ययाय नमः। ॐ भूताय नमः। ॐ दक्षाय नमः। ॐ अध्यक्षाय नमः। ॐ द्विजप्रियाय नमः। ॐ अग्निगर्भचिते नमः। ॐ इन्द्रश्रीप्रदाय नमः। ॐ वाणीप्रदाय नमः। ॐ अव्ययाय नमः। ॐ सर्वसिद्धिप्रदाय नमः।